सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तु ते अस्य श्रीललितासहस्रनामस्तोत्रमालामन्त्रस्य वशिन्यादिवाग्येवतारुषयः अनुष्टुप्छन्दः श्रीललिता परमेश्वरी देवता श्रीमद्वाग्रुवकूटेति बीजम् मध्यकूटेति शक्तिः शक्तिकूटेति कीलकम् मूलप्रकृतिरिति ध्यानम् मूलमन्त्रेणाङ्गन्यासम् करन्यासम् च कुर्यात् मम श्रीललितामहात्रिपुरसुन्दरी प्रसादसिद्धिद्वारा चिन्तितफलावाप्यर्थे जपे विनियोगः सिन्दूरारुण विग्रहान् त्रिणयनान् माणिक्यमौलिस्सुरतारानायकशेखरान् स्मितमुखी पाणिभ्या मलिपूर्णरत्न च शकन् रक्कोत्पलम् बिभ्रतीम् सौम्यान् रत्नगस्त ध्यायेत् परामम्बिका करुणान् करुणातरङ्गिताक्षीन् धृतपाशाङ्कुश पुष्पबाणचापाम् अणिमादिभिवृतां मयूख्यरहमित्येवा विभावये भवानी ध्यायेत् पद्मासनस्थां विकसितवदनां पद्मपत्रायताक्षीं हेमाभां पीतवस्त्राङ्करकलितलसद्धेम पद्मां वराङ्गी सर्वालङ्कारयुक्तान् सततमभयदां भक्तनग्रां भवानीं श्रीविद्यां शान्तमूर्तिं सकलसुरमुतान् सर्वसम्पत्पदात्रीन् you i why कामित फल गणनी इडुत हरसु अष्ट लक्ष्मी श्री महलक्ष्मी जयमङ्गण मङ्गण मङ्गळ गोरवनहल् श्री महलक्ष्मी शुभ मङ्गळ श्री महलक्ष्मी शुभ मङ्गळ श्री महलक्ष्मी शुभ मङ्गळ स्म चामुन्देश्वरी दे शरणु शरणिन्दु चामुन्देश्वरी शरणु ूरु नसर्गवी स्म दे, चामुण्डेश्वरी शरणु शरणिन् स्वर्गवीडा स्वतन्त्र वे स्मरिसुतिदे चामुण्डेश्वरी शरणुश शर... अनुशा भुवनेश्वरि चामुण्डेश्वरि निरुगदि हरसो जय जननी बन्दे निन्नया भय विले निले सनि नन हृदयम् श्री भुवनेश्वरि चामुण्डेश्वरि निरुधि बन्दे निन्नया भय विले निले सनि